श्रीमद् रामायणे सुन्दरकाण्डे 31 सर्गः। एवं बहुविधां चिन्तां चिन्तयित्वा महाकपिः शंशवे मधुरं वाक्यं वैदेह्या व्याजहार च। राजा दशरथो नाम रथकुञ्जरवाजिमान् पुण्यशीलो महाकीर्तिः ऋजुरासीन्महायशाः राजर्षीणां गुणश्रेष्ठः तपसा चर्षिभिः समः चक्रवर्तिकुले जातः पुरन्दरसमो बले अहिंसारधिरक्षुद्रो गृणी सत्यपराक्रमः मुख्यश्चेक्ष्वाकुवंशस्य लक्ष्मीवान् लक्ष्मीवर्धनः पार्थिवव्यञ्जनैर्युक्तः पृथुश्री पार्थिवर्षभः पृथिव्यां चतुरन्तायां विश्रुतः सुगतः सुखी तस्य पुत्रप्रियो ज्येष्ठः ताराधिपनिबाणनः रामो नाम विशेषज्ञः श्रेष्ठः सर्वधनुष्मतां रक्षिता स्वस्य वृत्तस्य स्वजनस्यापि रक्षिता जीवलोकस्य धर्मस्य च परन्तपः तस्य सद्याभिसन्धस्य वृद्धस्य वचनात् पितुः स भार्यः सह भ्रात्रा वीरप्रव्राजितो वनं तेन तत्र महारण्ये मृगयां परिधावता राक्षसा निहता शूरा बहवः कामरूपिणः गणस्थानवधं श्रुत्वा हतौ च करदूषणौ ततस्त्वं मर्षापहृता जानकी रावणेन तु वञ्चयित्वा वने रामं मृगरूपेण मायया समागमानस्तां देवीं रामः सीताम् अनिन्दिताम् आससादवने मित्रं सुग्रीवं नाम वानरं ततः स वालिनं हत्वा रामः परपुरञ्जयः प्रायच्छत्कपिराज्यं तत् सुग्रीवाय महाबलः सुग्रीवेनापि सन्दिष्टाः हरयः कामरूपिणः दिक्षु सर्वासु तां देवीं विचिन्वन्ति सहस्रशः अहं सम्पादिवचनात् शतयोजनमायतम् अस्याः हेतोर्विशालक्ष्याः सागरं वेगवान् प्लुतः यथा रूपां यथा वर्णां यथा लक्ष्मीं च निश्चिताम् अस्रौषं राघवस्याहं सेयम् आसादिता मया विररामैवम् उक्त्वासौ वाचं वानरपुङ्गवः जानकी चापि तच्छ्रुत्वा विस्मयं परमं गता ततः सा वक्रकेशान्ता सुकेशी केशसंवृतम् उन्नम्य वदनं भीरुः शिंशपाम् अन्ववीक्षत निशम्य सीतावचनं कपेश्च दिशश्च सर्वा प्रतिशच्च वीक्ष्य स्वयं प्रहर्षं परमं जगाम सर्वात्मना राममनुस्मरन्ति सा तिर्यगूर्ध्वं च तदाप्यतस्तात् निरीक्षमाणा तम् अचिन्त्य बुद्धिं ददर्श पिङ्गाधिपतेरमाद्यं वातात्मजं सूर्यमिवोदयस्तम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 31 सर्गः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम आञ्जनेयमूर्ति की जय सद्गुरुनाथ महाराज की जय। श्रीमद् रामायणे सुन्दरकाण्डे 32 सर्गः। ततः शाकान्तरे लीनं दृष्ट्वा चलितमानसा वेष्टितार्जुनवस्त्रं तं विद्युत्सङ्गादपिङ्गलं सा ददर्श कपिं तत्र प्रश्रितं प्रियवादिनं पुल्लाशोकोत्कराभासं
तप्तचामीकरे क्षणं मैथिली चिन्तयामास विस्मयं परमं गता। अहो भीमम् इदं रूपं वानरस्य दुरासदं दुर्निरीक्ष्यम् इति ज्ञात्वा पुनरेव मुमोहसा विललापवृषं सीता करुणं भयमोहिता। राम रामेति दुःखार्ता लक्ष्मणेति च भामिनी रुरोध बहुधा सीता मन्दं मन्दस्वरा सती। सा त्वं दृष्ट्वा हरिश्रेष्ठं विनीदवदुपस्थितं मैथिली चिन्तयामास स्वप्नोऽयमिति भामिनी। सा वीक्षमाणा पृथुभुग्नवक्त्रं शाकामृगेन्द्रस्य यदोक्तकारं ददर्श पिङ्गाधिपतेरमात्यं वातात्मजं बुद्धिमतां वरिष्ठं। सा तं समीक्ष्यैव वृषं विसज्ञा गता सुकल्पेव बभूव सीता। चिरेण संज्ञां प्रतिलभ्य भूयो विचिन्तयामास विशालनेत्रा। स्वप्ने मयायं विकृतोऽत्यदृष्टः शाकामृगशास्त्रगणे निषिद्धः। स्वस्त्यस्तु रामाय स लक्ष्मणाय तथापि तुर्मे जनकस्य राज्ञः। स्वप्नोऽपि नायं न हि मेऽस्ति निद्रा शोकेन दुःखेन च पीडितायाः। सुखं हि मे नास्ति यतोऽस्मि हीना तेनेन्दुपूर्णप्रतिभाननेन। रामेति रामेति सदैव बुद्ध्या विचिन्त्य वाचा ब्रुवती तमेव तस्यानुरूपां च कथां तमर्थम् एवं प्रपश्यामि तथा शृणोमि। अहं हि तस्याद्य मनोभवेन सम्पीडिता तद्गतः सर्वभावा विचिन्तयन्ती सततं तमेव तथैव पश्यामि तथा शृणोमि। मनोरथस्य इति चिन्तयामि तथा विबुद्ध्या च वितर्कयामि। किं कारणं तस्य हि नास्ति रूपं सुव्यक्तरूपश्च वदत्ययं मां। नमोऽस्तु वाचस्पतये वज्रिणे स्वयंभुवे चैव हुताशनाय च। अनेन चोक्तं यदिदं ममाग्रतो वनौकसा तच्च तथास्तु नान्यथा। इत्याशे श्रीमद् रामायणे सुन्दरकाण्डे 32 सर्गः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।